प्रियाः छात्राः, ईपीजी पाठशालायां भवतां समेषां भूयो भूयः अभिनन्दनं। मत्पक्षतः भवतां समेषां कृते अहं स्वागतं व्याहरामि। सर्वप्रथमं स्वकीयं परिचयं दातुम् इच्छामि। अहमस्मि मिश्रोभिराजराजेन्द्रः। प्राक् इलाहाबाद विश्वविद्यालये मया संस्कृतम् अध्यापितं, पश्चात् हिमाचलप्रदेशस्थे शिमला विश्वविद्यालयेपि संस्कृतम् अध्यापितं, अन्ते च निर्व्यूढं मया कुलपतिपदं वाराणसीस्थे सम्पूर्णानन्दसंस्कृतविश्वविद्यालये। इदानीं सुरभारतीं सेवमानो स्वकीयं समयम् अतिवाहयामि। अद्य भवत्समक्षं भारतीयां चित्रकलाम् अधिकृत्य किञ्चित् वक्तुम् इच्छामि। भवन्तः सर्वे जानन्ति यत् कलायाः विविधानि रूपाणि भवन्ति। वेदमन्त्रेषु तावत् इयं सृष्टिः एव कलारूपेण व्याख्याता वर्तते। एकस्मिन् मन्त्रे इदमुच्यते, पश्य देवस्य काव्यं न ममार न जीरियति। अर्थात् इयं निखिला सृष्टिः एव, अयं संसारः एव तस्य परमेश्वरस्य काव्यभूता रचना वर्तते, तस्य कलामयी सृष्टिः वर्तते। इयं कला न ममार न जीरियति, अर्थात् इयं कला शाश्वती वर्तते, चिरन्तना वर्तते। इयं सृष्टिरूपिणी कला न कदापि म्रियते न वा जीरियति। एवं हि संसारः एव कलामयः प्रतीयते, तस्याः कलायाः विविधानि रूपाणि भवन्ति। सा कला सूक्ष्मापि वर्तते, अनुभवसिद्धापि वर्तते, अथ च नेतेन्द्रियग्राह्यापि वर्तते, स्थूलरूपापि वर्तते। परन्तु तस्याः कलायाः संस्कृतभाषायां विपुलं वाङ्मयं परिलक्ष्यते। प्रत्येकं कलायाः विपुलं वाङ्मयं परिलक्ष्यते। मूर्तिकला वा स्यात्, चित्रकला वा स्यात्, सङ्गीतकला वा स्यात्, अभिनयकला वा स्यात्, कलायाः विविधानि रूपाणि वर्तन्ते। और सर्वासां तासां कलानां पृथक् पृथक् विपुलं वाङ्मयम् अपि वर्तते, सुविस्तृतं वाङ्मयं वर्तते, येन भारतीयवाङ्मये अथ च वैश्विके वाङ्मये कलायाः पराप्रतिष्ठा वर्तते। अद्य अस्मिन् व्याख्याने भवतां परिचयः चित्रकलया सार्धं कारयितुम् इच्छामि। भारतीया चित्रकला कीदृशी वर्तते, चित्रकलाम् अभिलक्ष्य किञ्चित् ब्रवीमि। प्रिय विद्यार्थिनः, सर्वासां कलानां समानमेव लक्ष्यं भवति, तल्लक्ष्यम् अस्ति अवस्थानुकरणम् इति। यद्यपि लक्ष्यमिदं रूढं प्रतीयते नाट्यसन्दर्भे, परन्तु गभीरविमर्शे कृते सति प्रतीयते यत् लक्षणमिदं सर्वकलासाधारणम् एव। यथा रङ्गमञ्चोपरि प्राकृतनटैः प्राचीनपात्राणां रामादीनाम् अवस्थायाः अनुकरणे कृते सति साधारणीकरणमहिम्ना रसानुभूतिर्जायते रङ्गस्य, तथैव चित्रेपि, तथैव सङ्गीतेपि, तथैव मूर्तौ चापि, तथैव पुनः पुत्तलिका नर्तनेपि साधारणीकरणमहिम्ना रसस्य अनुभूतिः समेषां दर्शकानां जायते। परन्तु चित्रकर्म महीयते सर्वेषु कलाप्रकारेषु। अस्मिन् सन्दर्भे विष्णुधर्मोत्तरपुराणाभिमता विचाराः विमर्शनयोग्याः वर्तन्ते। भारतीयसौन्दर्यशास्त्रस्य विस्तारो विविधासु कलासु एव दृश्यते। स्थापत्यं, चित्रं, सङ्गीतं, शिल्पं, काव्यं सर्वाणि अत्र अन्तर्भवन्ति। इदमपि तावद् वैशिष्ट्यं यत् भारतीयकलानां पृष्ठभूमौ क्वचित् धार्मिकी दृष्टिरेव प्रभवति।
वास्तुदेवस्य वास्तुमाध्यमेन नादब्रह्मणः संगीतमाध्यमेन मल्लिकाक्षवाहिन्याः सरस्वत्याः काव्यमाध्यमेन रूपब्रह्मणः प्रतिष्ठा चित्रमाध्यमेन कृत्वा उपासकास्तेषां समर्चनं कुर्वन्ति। तद्यथोक्तं हयशीर्षपञ्चरात्रे चिन्मयस्याद्वितीयस्य निष्कलस्याशरीरिणः उपासकानां कार्यार्थे ब्रह्मणो रूपकल्पना। अर्थात् यत् परब्रह्म चिन्मयम् अद्वितीयं निष्कलं शरीररहितं च भवति तस्यापि रूपं कल्प्यते उपासकानां भक्तानां कृते। भोजदेवप्रणीते समरांगणसूत्रधारेपि वास्तुमूर्तिचित्रेषु चित्रस्यैव प्राधान्यं लोकप्रियत्वञ्च अंगीकृते। मालवेश्वरो भोजः कथयति अथ चित्रकर्म प्रपञ्चयिष्यामः, चित्रमेव हि सकलशिल्पप्रधानाङ्गं लोकप्रियञ्च कर्म वरीवर्ति। आचार्य भुवनदेवोऽपि यद्यपि वास्तुकलान्तर्गततया वास्तुनिर्माणस्य नागरवेसर द्राविडादि शैलीनाम् अतिविस्तृतं वर्णनं करोति, परन्तु अपराजितपृच्छाकारः चित्रकलाम् एव प्रशंसति अतिशयेन। तद्वच्चित्रमयं विश्वं चित्रं विश्वे तथैव च, इदं निखिलमेव विश्वं चित्रमयं प्रतिभाति, चित्रं चापि विश्वमयम् एव भवति, तदेव सत्यं भुवनदेवः प्रकटयति। आत्मा चात्मस्वरूपेण चित्रवत् सृष्टिकर्मणि आत्मरूपमिदं पश्येत् दृश्यमानं चराचरम्, आत्मानञ्च शिवं पश्येत् यद्वच्च जलचन्द्रमाः तद्वच्चित्रमयं सर्वं शिवशक्तिमयं परम्। इदानीं तावत् चित्ररचनायाः का परम्परा वर्तते भारते वर्षे, इमं प्रसङ्गम् अधिकृत्य किञ्चित् ब्रवीमि। आवेदेभ्यः चित्ररचनापरम्परा अनवच्छिन्नावलोक्यते। पौराणिकवाङ्मये पदे पदे चित्ररचनायाः सन्दर्भो अवाप्यते। श्रीमद्भागवतस्य दशमस्कन्धोत्तरार्धे समायाति उषानिरुद्धप्रणयसन्दर्भः। दानवराजस्य बाणासुरस्य पुत्री उषा स्वप्ने कृष्णपौत्रम् अनिरुद्धं पश्यति, तेनोपभुज्यते च। प्रबुद्धा सती सा यदा अनिरुद्धम् अनवाप्य विकला जाता तदा तत्सखी चित्रलेखा तत्परितोषार्थं तत्प्रणयिनं प्रत्यभिज्ञातुं च प्रख्यातराजवंशोत्पन्नकुमाराणां चित्रम् एकैकशः निर्मितवती। अथ चित्रलेखया कृष्णचित्रे निर्मिते एव उषा लज्जा विधुरा जाता, परन्तु नायं मम वल्लभः इत्युक्तवती। ततश्च चित्रलेखा प्रद्युम्नं पश्चाच्च अन्ते अनिरुद्धं चित्रितवती। अनिरुद्धम् अवलोक्य एव उषा प्रणयभारभुग्ना जाता। ततश्च महायोगिनी चित्रलेखा अनिरुद्धं प्रसुप्तम् एव स्वयोगबलेन द्वारकातः शोणितपुरम् आनीनाय इति कथा सविस्तरम् उपवर्णिता श्रीमद्भागवते पुराणे। अभिजातसंस्कृतवाङ्मयेऽपि चित्ररचनायाः नैके सन्दर्भाः प्राप्यन्ते। कविकुलगुरुकालिदासप्रणीते मेघदूते उत्तरभागे विरही यक्षः स्वप्राणप्रियायाः चित्रं निर्माति, तदयं प्रसङ्गः। यथा त्वामालिख्य प्रणयकुपितां धातुरागै शिलायाम् आत्मानन्ते चरणपतितं यावदिच्छामि कर्तुम्, अस्त्रैस्तावन्मुहुरुपचितैर्दृष्टिरालुप्यते मे, क्रूरस्तस्मिन्नपि न सहते सङ्गमं नौ कृतान्तः। अत्र तावत् कविः चित्ररचनोत्तरं नायकव्यवहारं निरूपयति, परन्तु अभिज्ञानशाकुन्तले तु चित्ररचनायाः समग्रोऽपि विधिः एव वर्णितः। कालिदासः चित्रकारस्य मनोविज्ञानं प्रकाशयते। कस्याश्चिन्नायिकायाः नायकस्य वा रूपं सर्वप्रथमं मानसपटले एव अवतरति, ततश्च शनैः शनैः रेखासु अन्ते च साङ्गोपाङ्गतां भजते। चित्रकारः स्यात् कविर्वा, सर्वप्रथमम् असौ रूपसौन्दर्यं चित्तभूमौ एव समानयति। कीदृशं भवेद् अस्याः नयनयुगलं, कीदृशी भवेद् नासा, कीदृशं भवेच्चिबुकं, कीदृशं कपोलद्वयं, कीदृशी मुखाकृतिः,
कियदुत्तुंगौ श्याताम उरोजौ कीदृशी च त्रिवली इति भृशं मनसा ध्यायम ध्यायमेव चित्रकारो रमणी रूपम अंकयति। अतएव मनोधरातलादेव करगदतलम अवतरति रूपांकनम तच्च अभिदधाति कालिदासः शकुंतला संदर्भे चित्ते निवेश्य परिकल्पित सत्वयोगा रूपोच्चयेन मनसा विधिना कृतानु स्त्री रत्न सृष्टिरपरा प्रतिभाति सा मे धातुर्विभुत्व मनुचिन्त्य वपुश्च तस्याः। कालिदासः आलेख्य निर्माणस्य समग्राम अपि प्रक्रियां प्रस्तौति। आलेख्यं भवति विरहिणां मनोविनोदोपायः। रोहित मत्स्योदरात् समवाप्य रत्नांगुलीयकं यदा दुष्यन्तः शकुंतला वियोगे पश्चाताप विधुरः संजायते तदा आत्मविनोदार्थं तस्याः चित्रं निर्माति। तत् अपूर्णं चित्रं पूर्णं विधातुं पुनरसौ तदा तत् आनाययति प्रतिहारी माध्यमेन। सर्वमपि चित्र रचनोपकरण जातम् तत्र सन्निहितं वर्तते यथा विविधवर्णाः कूर्चिका तूलिका चित्रपटः इत्येवमादि। विदूषकः पृच्छति भो वयस्य किं किम् अपरम् अत्र निर्मातव्यं तिष्ठति। तदा दुष्यन्तः समुत्तरयति कार्यासैकतलीनहंसमिथुना श्रोतो वहा मालिनी पादास्तामभितो निषण्णहरिणाः गौरी गुरो पावनाः शाखालम्बितवल्कलस्य चतरोर्निर्मातुमिच्छाम्यधः शिङ्गे कृष्णमृगस्य वामनयनं कण्डूयमानां मृगीं। चित्रे यथा वर्णस्य प्रगाढतयैव पयोधरादीनाम् अङ्गानाम् उच्चता गाढत्वाभावेनैव यथा नाभिगाम्भीर्यं प्रदर्श्यते तत्सर्वम् अपि वर्णयति कालिदासः अति श्लक्षणतया। वस्तुतः योगिनाम् इव कलाकाराणामपि भवति कोऽपि मनस्समाधिः। कविः स्थपतिः मूर्तिकारः चित्रकारः कोऽपि स्यात् देवानुकम्पां विना न भवति कोऽपि कृतार्थः। यस्य साधना यावती परिपक्वा भवति स जायते तावानेव विलक्षणः कालजयी च। तञ्जावूरस्थ बृहदीश्वरमन्दिरस्य मुख्यस्थपितेः करूरथेवरस्य विषये प्रसिद्धमिदं यदसौ त्रिकालज्ञो भविष्यदर्शी सम्प्राप्त शिवानुग्रहश्चासीत्। मन्दिरस्य आयुष्यं घोषयितु कामः एव असौ देवालयस्य उत्तरवर्तिन्यां भित्तौ कस्यापि पाश्चात्यजनस्य चित्रम् अङ्कितवान्। तदधुनापि तत्रैव द्रष्टुं शक्यते। तेन चित्रेण असौ कथयितुम् इच्छो आसीत् यद् एतज्जातीयजनागमनसमकालं यावत् अयं देवालयः अक्षुण्णः स्थास्यति। मन्दिरं निर्मितं दशम ख्रिस्ताब्दे परन्तु पाश्चात्यास्तत्रागताः अष्टादशे ख्रिस्ताब्दे। अनेन दृष्टान्तेन कलाकाराणां योगित्वं सिद्ध्यति। यदिनां चित्रकारस्य साधना अपरिपक्वा स्यात् तर्हि कृतिरपि तस्योपहासास्पदा एव भविष्यति। यथोक्तं केनापि गणनाथं प्रकुर्वाणो रचयामास वानरम्। इदानीं तावत् चित्ररचनायाः शिल्पं किं भवति, चित्ररचनायाः विज्ञानं कीदृशं भवति इति विषयम् अवलम्ब्य किञ्चिदुच्यते। तत्र तावत् बहवः चित्ररचनायाः ग्रन्थाः वर्तन्ते। सर्वेषु ग्रन्थेषु पुष्कला सामग्री वर्तते। सा सर्वापि सामग्री युगपदेव अत्र उपस्थापयितुं न शक्यते। तथापि ये मुख्याः बिन्दवः वर्तन्ते तेषां बिन्दूनां परिचयः अत्र मया दीयते। चित्ररचनायां तत्त्वत्रयम् अपेक्षते। प्रथमं तावत् चित्राधारः अर्थात् चित्रफलकम् अन्यद् वा वस्तु यदुपरि चित्रं निर्मीयेत्। द्वितीयं तावत् चित्रसाधनं तूलिका कूर्चिका वा येन चित्रं निर्मीयेत् निर्माणानन्तरं विविधवर्णप्रयोगैः अनुरञ्जेत् च। तृतीयं तावत् चित्रविषयः अर्थात् चित्रसामग्री वा चित्रणीयं वस्तु वा। चतुर्थमपि तत्त्वं तावत् सम्भवति स्वयं चित्रकारः यः चित्रं निर्मिमीते। एवं हि चित्रप्रक्रियायां
चित्रकारस्तु भवति निमित्त कारणम् अर्थात इंस्ट्रूमेंटल कॉज आंग्ल भाषायाम्। अन्यानि वस्तूनि भवन्ति तावत् उपादान कारणम् मटेरियल कॉज आंग्ल भाषायाम्। अजंता एलोरादि पाषाण गुहासु यानि चित्राणि अंकितानि तेषाम् आधारो वर्तते गुहानाम् पाषाण भित्तयः एव। परंतु सहस्रमितासु पांडुलिपिषु श्रीमद्भागवत भगवद्गीता गीत गोविंदादि संबद्धासु यानि चित्राणि प्रांतभागे निर्मितानि तेषाम् आधारस्तु ताडपत्रम् भूर्जपत्रम् बलकलम् करगदम् वा वर्तते। काष्ठपट्टिका प्रयुक्त मंदिरेषु केषुचन काष्ठपट्टिकैव वर्तते चित्राधारः। हिमाचल प्रदेश स्थिते हिडिंबा मंदिरे चिंतपूर्णी मंदिरे वा शैलीयं द्रष्टुं शक्यते। वस्त्रोपरि चित्रांकनस्य कला अतीव लोकप्रिया दृश्यते राष्ट्रस्य विविधेषु भागेषु। नाट्यादि प्रयुक्त मंच जवनिकासु विवाहादि मंगलावसरेषु समुपयुक्त वितानेषु च चित्रांकनं वस्त्रोपर्येव भवति। आस्तां तावत् एतत् सर्वं लोकेपि रमणीनां विविधाः शाट्यः दुकूल निर्मिताः तूल निर्मिताः चित्रांकिताः एव भवन्ति। मिथिला क्षेत्रे या मधुवनी चित्रकला अतितराम प्रसिद्धा सापि आदौ गोमयोपलिप्त मृत्तिका भित्तौ एव विधीयते स्म। परंतु अद्यत्वे सा मधुवनी चित्रांकन विधि क्व नैव दृश्यते। विपणौ लभ्यमानानि वान चित्रित कोटिक वस्त्राणि बेलबूटा इति भाषायां विविध पशु पक्षी पुष्पाभिनेत्री चित्रमंडितान्येव संदृश्यन्ते। सर्वत्रापि चित्रस्यैव प्रागल्भ्यं संदृश्यते। येपि प्रसिद्धाः राजनेतारः अभिनेतारः अभिनेत्यः पादकन्दुक हस्तकन्दुक कर करंडक कन्दुक संक्रीडकाः अन्ये वा धावक भारोत्तोलका मल्लयोद्धारः तेषामपि चित्राणि प्रायशः नागराणां छबिल्लानां वा लडहानां अर्धबाहुकोपरि दृश्यते एव। इदानीं तु लेखनी पादत्राण दूरभाष यंत्रादिकं सर्वमेव वस्तुजातं चित्रांकितं दृश्यते। इत्यहो चित्रस्य विस्तारः। सर्वत्रापि चित्रं दृश्यते। सर्वेषु वस्तुषु चित्रं दृश्यते। प्राचीनकाले भूपतीनां अंतःपुरे चित्रशाला अवश्यं भवति स्म। चित्रसारी इति कथ्यते स्म लोकभाषायां। तस्यां चित्रशालायां विविधानि विवाह मृगया युद्धादि दृश्यानि अंकितानि भवन्ति स्म। भूपतीनां जीवनम् अवलम्ब्यापि चतुर चित्रकृतिभिः चित्रपटानि निर्मीयन्ते स्म। उत्तररामचरित नाटके गर्भभार मंथरां वैदेहीं विनोदयितुं रामभद्रः अर्जुन नामना चित्रकारेण घटितं निर्मितं चित्रपटं लक्ष्मणेन आनाय्य प्रदर्शयति। तस्मिन् चित्रपटे सानुजस्य सपरिवारस्य रामस्य सर्वमपि जीवनवृत्तं कौशलपूर्वकं चित्रितम् आसीत्। तत्सर्वं दृष्ट्वा वैदेही प्रहिष्टा जायते। परन्तु समायाते एव दंडकारण्य प्रसंगे सा समुद्विग्ना जायते। कथयति च आर्य अलम अलम एतावत् पर्यन्तमेव ममासीत् सुलभं भवत् साहचर्यम्। चित्रपटानाम् इमे सन्दर्भाः अन्यत्रापि विद्यन्ते। वस्तुतः चित्रपट दर्शन मात्रेण प्रत्यभिज्ञानुभूतिः इव जायते स्म। तत्ता इदन्ता चेत्युभयमपि सकृदेवोपस्थितं जायते स्म येन व्यतीतमपि दुर्ग्राह्यं जीवनवृत्तं वर्तमान घटितम् इव प्रत्यग्रम अनुभूयते स्म। चतुष्षष्ठिकलासु चित्ररचनायाः प्रधानं स्थानं वर्तते इति इत्यत्र न कापि संशीतिः। भरत प्रोक्ते नाट्यशास्त्रेपि महता विस्तरेण वर्णितं यत् निर्मिते सति नाट्यवेश्मनि तस्य सज्जा क्रियते स्म। तत्र त्रीणि कर्माणि प्राधान्येन परिगणितानि भित्तिकर्म दारुकर्म चित्रकर्म। एवं हि नाट्यशालायामपि चित्रकर्मणः माहात्म्यम् आसीदेव। इदानीं तावत् चित्रतुर्गन्यायम् अधिकृत्य किञ्चिदुच्यते। चित्रतुर्गन्यायः यद्यपि काव्यशास्त्रस्य विषयः वर्तते परन्तु तस्यापि तावत् चित्रप्रसङ्गे
किंचित विशिष्टम महात्म्यम वर्तते एव। चित्रैः कथम रसानुभूतिर्जायते इत्यपि महत्वपूर्णः प्रश्नः। तत्र आचार्य भरतस्य प्रख्यातम रस सूत्रम विभावानुभाव व्यभिचारी संयोगात रस निष्पत्ति इति विवृणवानाः चत्वारः आचार्याः प्रथंग मतानि स्वानि प्रस्तुवन्ति। आचार्य लोल्लटः मीमांसकः वर्तते, तस्य सिद्धान्तः वर्तते उत्पत्तिवादः। आचार्य शंकुकः नैयायिकः वर्तते, तस्य सिद्धान्तः वर्तते अनुमितिवादः। आचार्य भट्टनायकः सांख्याचार्यः वर्तते, तस्य सिद्धान्तोस्ति भुक्तिवादः। अन्ते च आचार्य अभिनवगुप्तपादाचार्यः यः अस्ति प्रत्यक्ष प्रत्यभिज्ञा दार्शनिकः, तस्य सिद्धान्तः उच्यते अभिव्यक्तिवादः इति। अत्र नैयायिकः शंकुकः अनुमानेन रसानुभूतिम् आचष्टे, स्वमत प्रकाशनार्थम् असौ चित्रतुर्गन्यायम् आश्रयते येन चित्रदर्शनं यज्यते, येन चित्रस्य माहात्म्यं सिद्धं भवति। वायुवेगेन धावन्तं तुर्गं दृष्ट्वा यथा दर्शकः तद्वेगस्य अनुमानं विधाय आनन्दमग्नो जायते, रसञ्च अनुभवति, तथैव मञ्चोपरि रामादीनां पात्राणां विश्वस्तं जीवन्तं च अभिनयं दृष्ट्वा नटानां दर्शको रसमग्नो जायते। स खलु चित्रलिखिते पितुरंगे सजीवस्य तुर्गस्य धावनम् अनुमायैव रसानन्दनिर्भरो जायते। एवं हि प्रत्नपात्राणां रामादीनां सुखं दुःखं च प्रत्यग्रनटेषु अनुमाय दर्शको रसोद्रेकम् अनुभवति। तेन दृष्टान्तेन चित्राणां निर्मितिरहस्यं दर्शनं वा सुस्पष्टं जायते। यथा विश्वस्त चित्रकृता चित्रितः अश्वः निर्जीवः सन्नपि स्वमनोवेगं प्रत्यायत्येव, तथैव चित्रितदृश्यं निर्जीवं सदपि सजीवम् इव प्रतीयते। व्यङ्ग्यचित्राण्यपि कार्टून पदवाच्यानि अपि संविधानक साम्यमहिम्ना दर्शकान् अनुरञ्जयन्ति। नाम किमुच्येत पुनः तेषां चित्राणां विषये यानि सर्वथा अनुहरन्ति प्रकृतपात्राणि। येषु चित्रेषु अंगसौष्ठवं लावण्यं सौन्दर्यं वस्त्राभूषणादिजनितं रामणीयकं पराकाष्ठाम् उपगतं तिष्ठति, तानि तु हृदयहराणि भवन्त्येव। इदानीं चित्रकर्म प्राधान्य रहस्यं मया आख्यायते। चित्रकर्म प्राधान्ये रहस्यं किं भवति, तत्र तत्त्वं किं भवति, केन प्रकारेण चित्रकर्म महीयते इति विषयम् इमम् अवलम्ब्य किञ्चिदुच्यते। चित्रं हि सर्वशिल्पानां मुखं लोकस्य च प्रियम्, इदं समराङ्गणसूत्रधारे महाराजेन भोजेन उक्तं। चित्रं हि सर्वशिल्पानां मुखं लोकस्य च प्रियम्। मालवेश्वरभोजदेवेन कृतेयं चित्रकर्म प्रशंसा समीक्षणीया इव प्रतिभाति। किं वैशिष्ट्यं चित्रस्य, किं वा सर्वशिल्पाग्रेसरत्वं तस्य, तदुच्यते। अन्येषु शिल्पेषु पूर्णतायाः तावत् अवसरो नोपलभ्यते यथा चित्रकर्मणि। पाषाणनिर्मितमूर्तौ निर्मितम् अङ्गं गुणयुक्तं स्यात् दोषयुक्तं वा, तत्र नास्ति संशोधनावसरः। नेत्रद्वयं शास्त्रानुकूलं वर्तते न वा, ग्रीवाद्यङ्गानि औचित्यं बिभ्रति न वा, एते सर्वेऽपि प्रश्नाः वैयर्थ्यं भजन्ते मूर्तिकलायां। यतो हि सकृन्निर्मितो विग्रहो सकृन्निर्मिता मूर्तिः न कथमपि संशोधयितुं परिवर्तयितुं वा शक्यते। एवमेव वास्तुदोषाः अपि अमार्जनीयाः जायन्ते, असंशोधनीयाः जायन्ते। किञ्च सङ्गीतदोषाः अपि शृण्वतां वैरस्यम् उद्वेगं च जनयन्त्येव, तेऽपि दोषाः संशोधयितुं न शक्यन्ते। परन्तु चित्रकर्मणि तन्न दृश्यते। अत्र शतशः परिवर्तनं संशोधनं पुनर्निर्माणं कर्तुं शक्यते यावच्चित्रं पूर्णतां नोपपद्येत। मन्ये ततः एव भोजदेवेन आलेखस्य प्राधान्यं लोकप्रियत्वं च अङ्गीकृतं, यथा तेन उच्यते विश्वचित्रोपमं यस्मात् चित्रकर्म हि वर्तते तस्याङ्गान्यभिधीयन्ते येन सर्वाणि विस्तरात् वर्तिका प्रथमं तेषां
द्वितीयं भूमिबंधनं लेख्यं तृतीयं स्याद्रेखा कर्मापि च चतुर्थकं पञ्चमं कर्षकर्म च षष्ठं स्याद्वर्तनाक्रमः सप्तमं लेखकर्णं द्विजकर्म तथा अष्टमं सम्रांगण सूत्रधारे। एवं ही चित्रकर्मोपनिषत् प्रस्तूयते भोजदेवेन। स खलु आलेख्यकर्मणः अर्थात चित्रकर्मणः चित्ररचनाया अष्टांगानि उदाहरति। प्रथमं अंगं वर्तिका अथवा कूर्चिका, द्वितीयं भूमिबंधनं, तृतीयं लेख्यं, चतुर्थं रेखाकर्म, पंचमं कर्षकर्म, षष्ठं वर्तनाक्रमः, सप्तमं लेख्यकर्णं, अष्टमं च द्विजकर्म। शीर्षक मुखेन चित्ररचना रहस्यं प्रकाश्य भोजदेवः अमीषां प्रत्येकं अत सविस्तरं सूक्ष्मतया सांगोपांगं परिचाययति। तत् सर्वमपि विवरणं चित्रविषयकं प्रौढज्ञानं प्रमाणयति। चित्रप्रकल्पनं तावत् चित्ररचनातः प्रागेव जायते। प्रथमं तावत् चित्रकारः अति सूक्ष्मरेखया मनोभिलषितं रूपं अंकयेत्। तदंकन विषये विभोजदेवः कथयति, स्थूला रेखा न कर्तव्या बटांकुर निबोधिता, न्यूनलेखां न कुर्वीत प्लक्षांकुर समेव च, अश्वत्थांकुर रूपेण यत् विद्वत्स हि करत, उदुम्बरांकुर आकारो लेख्यकर्मणि शस्यते। अर्थात रमण्याः नेत्रादीनां अंगानां निर्माणं सर्वप्रथमं सूक्ष्मरेखाभिः एव करणीयं। सा च रेखा वटांकुर कल्पा स्थूला न भवेत्, न चापि प्लक्षांकुर कल्पा न्यूना, सा अश्वत्थांकुर कल्पा वक्रापि न भवेत्। तत् कीदृशी स्यात्? उदुम्बरांकुर सन्निभा श्लक्षणा सरला च। रूप निर्माण प्रसंगमपि महता विस्तरेण व्याख्याति भोजदेवः। प्रत्यंग निर्माणमसौ निर्दिशति, मुखमंडले ललाट नेत्र कर्ण कपोल चिबुकाधर कंठ पयोधर त्रिवली नाभि कटी प्रत्यंगानां हि निर्माणं केन कौशलेन केन शास्त्र प्रामाण्येन करणीयम् इति सप्रमाणं वक्ति भोजदेवः। तद्यथा नेत्र प्रसंगे असौ उदाहरति, तारका क्षित्रिभागेन कर्तव्या सुप्रतिष्ठिता, तारकायाश्च मध्येपि ज्योतिष्ट्रंशेन कल्पयेत। अर्थात संपूर्णस्यापि नेत्र विस्तारस्य त्रिभागेन तारका अर्थात नेत्र पुत्तलिका कृष्णवर्णा कर्तव्या, अथ च यावद् विस्तृता तारका तस्याः त्र्यंशेन ज्योतिर्बिन्दुः रेटिना इति आंग्लभाषायां कल्पनीयः। दिङ्मात्र निर्देशोऽयं विहितः चित्ररचना संदर्भे, परन्तु एतावतैव चित्रकर्म सूक्ष्मता अनुमातुं न शक्यते। यथा च सम्रांगण सूत्रधारे वर्णितं तथैव विष्णुधर्मोत्तर पुराणे चापि, परन्तु पुनरुक्ति भयात् तत्सर्वं अपिहीयते। अत्र इदानीं तावत् चित्रदर्शनम् अभिलक्ष्य किञ्चिदुच्यते। चित्रदर्शनम् अत्र विशिष्टाभिप्रायं। दर्शन शब्दोत्र तत्त्वमीमांसार्थकः। यद्यपि स्थूलदृष्ट्या चित्रं भवति कस्यापि चेतन जीवस्य अचेतन पदार्थस्य वा प्रतिकृतिः, वेदान्तदर्शनं ब्रह्ममात्रं सत्यं मनुते न संसारम्, अतएव संसृत्यङ्गभूतत्वात् चित्रस्यापि न किमपि महत्त्वम् इति केचित् वदन्ति, परन्तु तन्नोचितं प्रतिभाति। वेदान्तदर्शनमपि व्यावहारिकदृष्ट्या संसारस्य अस्तित्वम् अङ्गीकरोत्येव। यावदेव निराकारं निर्गुणं निष्कलं ब्रह्म सृष्टिं कर्तुकामः सगुणः साकारः सकलश्च जायते, तावदेव सर्वं विपरिवर्तते। तदा निराकारोऽपि परमेश्वरो मूर्तिमान् विग्रहवान् जायते। स रामी भूय कोदण्डं धारयति, मुकुन्दी भूय च मुरलीं वादयति, तावतैव चित्रकर्मणः दार्शनिकपक्षोऽवगम्यते। हयशीर्षपञ्चरात्रे इदं कथितं तावत् चिन्मयस्याद्वितीयस्य निष्कलस्याशरीरिणः उपासकानां कार्यार्थे ब्रह्मणो रूपकल्पना। सम्प्रति संक्षिप्यतेयं प्रसंगः, यथा हि नाट्यशास्त्रकारो भरतो नृत्यगीतवाद्यानाम् एकाभिप्रायत्वं महावाक्यत्वं समुद्घोषयति, तथैव समराङ्गणसूत्रधारकारो भोजदेवोऽपि सर्वासां कलानां सामञ्जस्यं प्रदर्शयति।
तद्यथा हस्तेन सूचयन्नर्थं दृष्ट्या च प्रतिपादयन् सजीव इव दृश्येत सर्वाभिनय दर्शनात् आंगिकेनैव चित्रे च प्रतिमा साम्यमुच्यते भवेद् गात्राय तं तस्मादनयोश्चित्रमाश्रितम्। अर्थात हस्तेन अभिप्रायं सूचयन् दृष्ट्या च मनोभावं प्रतिपादयन् आंगिकेन चाभिनयेन सर्वं प्रकटयन् नटो यथा सजीवः साक्षात् रामः एव दृश्यते तथैव चित्रे प्रतिमायां चापि तत्तद्देवानां पुराणपात्राणां वा गात्रम् आयतं भवति यच्च तेषां मूलव्यक्तित्वं तदेव भवति चित्रार्पितं मूर्त्यर्पितं वा। अत एव त्रिरूपतां बिभ्रदपि चित्रनाट्य विग्रहत्रयमपि एकमेव तत्त्वं भवति। प्रियाः विद्यार्थिनः, इदानीमहं स्वकीयं व्याख्यानं संक्षिपामि। भवद्भिः सर्वैः अनुभूतं यत् चित्ररचनायाः अतिशय महत्त्वं वर्तते संस्कृतवाङ्मये। अस्माकं पूर्वाचार्यैः, अस्माकं पूर्वविद्वद्भिः इदमेव कथितं यत् इयं सृष्टिः एव तावत् चित्ररचना कल्पा वर्तते। अत एव मालवेश्वरः भोजः, अन्ये चापि ग्रन्थकाराः एतन्मतं दृढयन्ति यत् विश्वे चित्रं प्रतिष्ठितं, चित्रे च विश्वं प्रतिष्ठितं, सम्पूर्णविश्वं चित्रम् एव प्रतिभाति। अत एव सर्वासु कलायाः शास्त्रेषु चित्रकलायाः यत् शास्त्रं तस्य समधिकं माहात्म्यं वर्तते। तत् तावत् चित्रम् अधिकृत्य मया बहु वक्तव्यम् अत्र उपस्थितं, पुष्कला सामग्री मया प्रस्तुता। तत्र तावत् श्रीमद्भागवतस्य प्रसङ्गोऽपि समायातः, वेदानां प्रसङ्गाः समायाताः, अभिजात संस्कृतवाङ्मयस्य अनेके प्रसङ्गाः समायाताः। तैः प्रसङ्गैः इदं तावत् स्फारीभूतम्, इदं तावत् स्पष्टं जातं यत् संस्कृतसाहित्ये संस्कृतभाषायां चित्रकलाम् अधिकृत्य विपुलवाङ्मयम् इदानीं विराजते। तद्वाङ्मयं चित्रकलायाः चित्रशास्त्रस्य सिद्धान्तमपि व्यवहारम् अपि उभयम् अपि तावत् पक्षं सम्यक्तया दृढयति। मन्ये अनेन भवतां चित्रविषयकं ज्ञानं परिपाकं यास्यति, चित्रविषयिणी भवदीया धारणा दृढा स्यात्। भवद्भिः सर्वैः मदीयम् इदं व्याख्यानं श्रुतम्, अतेव भवतां कृते अस्मत्पक्षतः भूरिशः धन्यवादाः विलसन्तु।